शरीरं सुरूपं सदारोगमुक्तं यशश्चारुचित्रं धनं मेरुतुल्यां गुरोरङ्धिपद्मे मनश्चेन्नलग्नं लग्नं ततः किं ततः किं ततः किं ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातां मनश्चेन्नलग्नं मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वञ्च गद्यं च पद्यं करोति गुरोरङ्धिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः पद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं क्षमामण्डले भूपभूपालवृन्दैः सदासेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं यशो मे गतं दिक्षुदानप्रतापा जगद्वस्तु सर्वङ्करे यत्प्रसादात् गुरोरङ्धिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं न भोगे न योगेन वाजिमेधेन कान्तासुखेनैव वित्तेषु चित्तां गुरोरङ्धिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहे न कार्ये न देहे मनोवर्तते मे त्वनर्घे पद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेत्वाञ्चितार्थं परब्रह्मसंज्ञां गुरोरुक्तवाक्ये मनो यस्य लग्नाम् अवधूतचिन्तनश्रीगुरुदेवदत्ता